दशमः सर्गः। तत प्रत्योषसि प्राप्ते प्राप्तधर्मार्थ निश्चयः राक्षसाधिपतेर्वेश्मभीमकर्मा विभीषणः शैलाग्रचयसङ्काशं शैलश्रृङ्गमिवोन्नतम् स्वविभक्तमहाकक्षं महाजनपरिग्रहं मतिमद्भिर्महामात्रैरनुरक्तैरधिष्ठितं राक्षसैराप्तपर्याप्तैः सर्वथ परिरक्षितं मत्तमातङ्गनिःश्वासैर् व्याकुलीकृतमारुतं शङ्खघोषमहाघोषं तूर्यसम्बाधनादितं प्रमदाजनसम्बाधं प्रजल्पितमहापथं तप्तकाञ्चननिर्यूहं भूषणोत्तमभूषितम् गन्धर्वानामिवासम् आलयं मरुतामिव रत्नसञ्चयसंवाधं भवनं भोगिनामिव तं महाभ्रमिवादित्यस्तेजोविस्तृतरश्मिवान् अग्रजस्यालयं वीरः प्रविवेश महाद्युतिः पुण्यान् पुण्याः घोषांश्च वेदवेद्भिरुदाहृतान् शुश्राव सुमहातेजा भ्रातुर्विजय संश्रितान् पूजितान् दधिपात्रैश्च सर्पिभिः सुमनुक्षतैः मन्त्रवेदविदो विप्रान् ददर्श स महाबलः सपूज्यमानो रक्षोभिर्दीप्यमानं स्वतेजसा आसनस्त्वम् आसनस्थं महाबाहोर्भवन्दे धनदानुजं सर्राजदृष्टिसम्पन्नम् आसनं हेमभूषितं जगामसमुदाचारं प्रयोज्याचारकोविदः सर्रावनं महात्मानं विजने मन्त्री सन्निधौ उवाच हितमत्यर्थं वचनं हेतुनिश्चितं प्रसाद्य भ्रातरं ज्येष्ठं सान्त्वेनोपस्थितक्रमः देशकालार्थसंवादी दृष्टलोकपरावरः यदा प्रभृति वैदेही सम्प्राप्तेह परन्तप तदा प्रभृति दृश्यन्ते निमित्तान्यशुभाणि च शुभाणिनः सस्फुलिङ्गः सधूमार्चिः सधूमकलुषोदयः मन्त्रसन्धुक्षितोऽप्यग्निर्नः संयगभिवर्धते अग्निष्टेष्वग्निशालासु तथा ब्रह्मस्थलिषु च सरीस्पृपाणि दृश्यन्ते हव्येषु च पिपीलिकाः गवां पयांसि स्कन्नाणि विमदावरकुञ्जराः दीनमश्वा प्रहेषन्ते नवग्रासाभिनन्दिनः खरोष्ट्राश्वतराराजन् भिन्नरोमा स्रवन्ति च न स्वभावेव तिष्ठन्ते विधानैरपि चिन्तिताः वायसा सङ्घशक्रूरा व्याहरन्ति समन्ततः स
समवेताश्च दृश्यन्ते विमानाग्रेषु संघशः गृद्राश्च परिलीयन्ते पुरेमुपरि पिण्डिताः उपपन्नाश्च सन्ध्ये द्वे व्याहरन्त्यशिवं शिवाः क्रव्यादानां मृगाणां च पुरीद्वारेषु सङ्घशः श्रूयन्ते विपुलघोषाः सविस्फूर्जितदणिस्वनाः श्रूयन्ते विपुलघोषाः सविस्फूर्जितनिस्वनाः तदेवं प्रस्तुते कार्ये प्रायश्चित्तमिदं क्षमम् रोचये वीरवैदेहीर्हगवाय प्रदीयताम् इदं च यदि वा मोहाल्लोभात्वा व्याहृतं मया तत्रापि च महाराज न दोषं कर्तुमर्हसि अयं हि दोषः सर्वस्य जनस्यास्योपलक्ष्यते रक्षसां राक्षसीनां च पुरस्यान्तःपुरस्य च प्रापणे चास्य मन्त्रस्य निवृत्ता सर्वमन्त्रिणः अवश्यं च मया वाच्यं यद्दृष्टमथवा श्रुतम् सम्प्रधार्य यथा न्यायं तद्भवान् कर्तुमर्हति इति स्वमन्त्रिणा मध्ये भ्राता भ्रातर मोचिवान् रावणं रक्षसां श्रेष्ठं पत्यमेतद्विभीषणः हितं महार्थं मृदुहेतुसंहितम् व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवाणुत्तरमेतदब्रवीत् भयं न पश्यामि कुतश्चिदप्यहं न राघव प्राप्स्यति जातु मैथिलीम् सुरैसहेन्द्रैरपि सङ्गरे कथं ममाग्रतस्थास्यति लक्ष्मणाग्रजः इत्येवमुक्त्वा सुरसैन्यनाशनो महाबलः संयते चण्डविक्रमः दशाननो भ्रातरमाप्तवादिनम् किसर्जयामास तदा विभीषणम् इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे दशमः सर्गः।